Hare Krishna. We are learning Mukundamala Stotram of Kulasekara Alvar. We have learned 9 verses. Today, Sutra number 10, 10th Shloka. Repeat after me. Ma bhihi Ma bhihi manda manda manaha manaha vichintya vichintya bahudha bahudha yamihi yami thiram chiram yatanaha yatana na eva na eva ami ami prabhavanti prabhavanti papa papa ripavaha ripavaha swami swami nanu nanu sridharaha sridharaha alasyam alasyam vyapaniya yapaniya bhakti bhakti sulabham sulabham ध्यायस्व yayasva मेरा आवाज इको आ रहा है जस्ट चेक नारायणम लोकस्य व्यसन अपनोदनकरः दास किम क्षमः क्षमः लाइन बाय लाइन रिपीट आफ्टर मी थोड़ा बड़ा लाइन है लिसन प्रॉपर्ली एंड रिपीट माभिर्मन्द मनो विचिन्त्य बहुधा यमीश्वरं यातनाः दो बार ईच लाइन बोलने वाला माभिर्मन्द मनो विचिन्त्य बहुधा यमीश्वर यातना यमीश्वरं यातनाः नैवामी प्रभवन्ति पापरिपवः स्वामी ननु श्रीधरः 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 आलस्यं व्यपनीय भक्ति सुलभं ध्यायस्व नारायणम् आलस्यं व्यपनीय भक्ति सुलभं ध्यायस्व नारायणम् लोकस्य व्यसनापनोदनकरो दासस्य किं न क्षमा लोकस्य व्यसनापनोदनकरो दासस्य किं न क्षमः
और एक बार, लोकस्य व्यसनापनोदन करो दासस्य किं न क्षमः। लोकस्य व्यसनापनोदन करो दासस्य किं न क्षमः। दो लाइन ध्यान से सुनकर अच्छी तरह दोहराना। माभिर्मन्द मनो विचिन्त्य बहुधा यमीश्वरं यातनाः नैवामी प्रभवन्ति पापरिपवः स्वामी ननु श्रीधरः। माभिर्मन्दमनो विचिन्त्य बहुधा यमीश्वरं यातनाः नैवामी प्रभवन्ति पापरिपवः स्वामी ननु श्रीधरः। आलस्यं व्यपनीय भक्ति सुलभं ध्यायस्व नारायणं लोकस्य व्यसनापनोदन करो दासस्य किं न क्षमः। आलस्यं व्यपनीय भक्ति सुलभं ध्यायस्व नारायणं लोकस्य व्यसनापनोदन करो दासस्य किं न क्षमाः। अभी पूरा श्लोक अच्छी तरह से सुनकर दोहराना। माभिर्मन्द मनो विचिन्त्य बहुधा यमीश्वरं यातनाः नैवामी प्रभवन्ति पापरिपवः स्वामी ननु श्रीधरः। आलस्यं व्यपनीय भक्ति सुलभं ध्यायस्व नारायणं लोकस्य व्यसनापनोदन करो दासस्य किं न क्षमः। माभिरमन्दमनो विचिन्त्य बहुधा यमीश्वर यातनाः नैवामी प्रभवन्ति पापरिपवः स्वामी ननु श्रीधरः। आलस्यं व्यपनीय भक्ति सुलभं ध्यायस्व नारायणं लोकस्य व्यसनापनोदन करो दासस्य किं न क्षमः। का मीनिंग देखेंगे। Alvar is addressing his own mind. O foolish mind, stop your fearful fretting about the extensive torments imposed by Yamaraja. How can your enemies, the sinful reactions you have accrued, even touch you? After all, is your master not the Supreme Lord, the husband of Goddess Sri? Cast aside all hesitation and concentrate your thoughts on Lord Narayana, whom one very easily attains through devotional service. What can that dispeller of the whole world's troubles not do for his own servant? Beautiful sloka. Now repeat after me in the tune. माभिर्मन्दमनो विचिन्त्य बहुधा यमीश्वरं यातनाः माभिरमन्दमनो विचिन्त्य बहुधा यमीश्वर यातनाः माभिर्मन्दमनो विचिन्त्य बहुधा यमीश्वरं यातनाः माभिरमन्दमनो विचिन्त्य बहुधा यमीश्वरं यातनाः नैवामी प्रभवन्ति पापरिपवः स्वामी ननु श्रीधरः नैवामि प्रभवन्ति पापरिपवः स्वामी ननु श्रीधरः नैवामी प्रभवन्ति पापरिपवः स्वामी ननु श्रीधरः नैवामि प्रभवन्ति पापरिपवः स्वामी ननु श्रीधरः
आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व नारायणम् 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 लोकस्य व्यपनापनोदन करो दासस्य किं न क्षमः लोकस्य व्यसनापनोदनकरो दास्यस्य किं न क्षमः Since this is the last line, tune has to change. लोकस्य व्यसनापनोदन करो दासस्य किं न क्षमः लोकस्य व्यसनापनो करो दासस्य किं न क्षमः लोकस्य व्यसनापनोदन करो दासस्य किं न क्षमः लोकस्य व्यसनापनोदनकरो दास्यस्य किं न क्षमः दो लाइन माभिर्मन्दमनो विचिन्त्य बहुधा यमीश्वरं यातनाः नैवामी प्रभवन्ति पापरिपवस्वामी ननु श्रीधरः माभिरमन्दमनो विचिन्त्य बहुधायमीश्वरं यातनाः नैवामि प्रभवन्ति पापरिभवः स्वामी नमो श्रीधरः माभिर्मन्दमनो विचिन्त्य बहुधा यमीश्वरं यातनाः नैवामी प्रभवन्ति पापरिपवस्वामी ननु श्रीधरः माभिर्मन्दमनो विचिन्त्य बहुधा यमीश्वरं यातनाः नैवामि प्रभवन्ति पापरिभवस्वामी ननु श्रीधरः आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व नारायणम् लोकस्य व्यसनापनोदन करो दासस्य किं न क्षमः आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व नारायणम् लोकस्य व्यपनापनोदनकरो दास्यस्य किं न क्षमाः आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व नारायणम् लोकस्य व्यसनापनोदन करो दासस्य किं न क्षमः आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व नारायणम् लोकस्य व्यसनापनोदनकरो दासस्य किं न क्षमः पूरा श्लोक ध्यान से दोहराना और अच्छी तरह से रिपीट करना। माभिर्मन्दमनो विचिन्त्य बहुधा यमीश्वरं यातनाः नैवामि प्रभवन्ति पापरिपवस्वामी ननु श्रीधरः आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व नारायणम् लोकस्य व्यसनापनोदन करो दासस्य किं न क्षमः माभिरमन्दमनो विचिन्त्य बहुधा यमीश्वरं यातनाः
नैवानि प्रभवन्ति पापरिभवस्यामेन ध्यायस्वनारायणं किं न क्षमस्य व्यसनापनोदनकरो दास्यस्य किं न क्षमः। One more time. माभिर्मन्दमनो विचिन्त्य बहुधा यमीश्वरं यातनाः नैवानि प्रभवन्ति पापरिपवस्वामी ननु श्रीधरः आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व नारायणम् लोकस्य व्यसनापनोदन करो ध्यासस्य किं न क्षमः। मन्दमनो विचिन्त्य बहुधा नैवानि प्रभवन्ति Verse number 11. कबाड़ वाले के जब मदद तुम दे दिए बक्सर कृपा करके मेरे पे और भगवान कृष्ण के ऊपर कृपा कर बीच में न बोलने की संकल्प रख। भव जलधि जलधि गतानाम नाम आहतानाम सुत दुहितृ कलत्र त्राण भार अर्दितानां विषम विषय तोये मज्जतां आप्लवानां भवति शरणं एकः जो नया एप्लीकेशन विष्णुपोतः नराणां लाइन बाय लाइन रिपीट आफ्टर मी। भव जलधिगतानां द्वंद्व वाताहतानां सुत दुहितृ कलत्र त्राण भारार्दितानां विषम विषय तोये मज्जताम् आप्लवानां भवति शरणम् एको विष्णुपोतो नराणाम्
भवति शरणं एको शरणं विष्णु नारायणं पुत्राणाम् तो नराणाम्। दो लाइन मेरे पीछे दोहराना। भव जलधि गतानां द्वंद्व वाताहतानां सुत दुहितृ कलत्र त्राण भारार्दितानां जलधि गतानां द्वन्द्ववाताहतानां दुहितृकलत्रत्राण भारादितानां विषम विषयतो ये मज्जताम् आप्लवानां भवति शरणम् एको विष्णुपोतो नराणाम्। विषम विषयतो मज्जताम् आप्लवानां भवति शरणमेको विष्णुपोतो नराणाम्। पूरा श्लोक। भव जलधि गतानां द्वंद्व वाताहतानां सुत दुहितृ कलत्र त्राण भारार्दितानां विषम विषयतो ये मज्जताम् आप्लवानां भवति शरणम् एको विष्णुपोतो नराणाम्। भव जलधि गतानां द्वन्द्ववाताहतानां विषयतो ये मज्जताम् आप्लवानां भवति शरणमेको विष्णुपोतो नराणाम्। नराणाम्। Material dualities. As they flounder in the perilous waters of sense indulgence, with no boat to help them, they are sorely distressed by the need to protect their sons, daughters, and wives. Only the boat, that is Lord Vishnu, can save them. Beautiful sloka. Repeat after me, line by line. Bhava jaladi gatanam dvandva vatahatanam. भव जलधि गतानां द्वन्द्ववाताहतानां Bhava jaladi gatanam dvandva vatahatanam. भव जलधि गतानां द्वन्द्ववाताहतानां Sutta duhitro kalatra trana bharardhitanam. Sutta duhitro kalatra trana bharardhitanam. Vishama vishayato ye majjatam aplavanam. Vishama vishayato ye majjatam aplavanam. Bhavati sharanam eko vishnu bhavati sharanam eko vishnu poto naranam. भवति शरणं विष्णुपोतो नराणाम् Bhavati sharanam eko vishnu poto naranam. भवति शरणं विष्णुपोतो नराणाम् Stop after sharanam and take eko word along with Vishnu. Bhavati sharanam eko vishnu poto naranam. भवति शरणं एको विष्णुपोतो नराणाम्
दो लाइन। भवजलधिगतानां द्वन्द्ववाताहतानां सुतदुहितृक्कलत्रत्राणभारार्दितानां भवजलधि भवजलधिगतानां भवजलधिगतानां द्वन्द्ववाताहतानां सुतदुहितृक्कलत्रत्राणभारार्दितानां भवजलधि विषमविषयतो ये मज्जताम् आप्लवानां भवति शरणं ये को विष्णुपोतो नराणाम् विषमविषयतो ये मज्जतामाप्लवानां भवति भवति शरणं एको विष्णुपोतो नराणाम् विषमविषयतो ये मज्जताम् आप्लवानां भवति शरणं ये को विष्णुपोतो नराणाम् विषमविषयतो ये मज्जतामाप्लवानां भवति भवति शरणं शरणं एको विष्णुपोतो नराणाम्। पूरा श्लोक ध्यान से सुनकर दोहराना। भवजलधिगतानां द्वन्द्ववाताहतानां सुतदुहितृक्कलत्रत्राणभारार्दितानां विषमविषयतो ये मज्जताम् आप्लवानां भवति शरणं ये को विष्णुपोतो नराणाम् भवजलधि गतानां द्वन्द्ववाताहतानां सुतदुहितृक्कलत्रत्राणभारार्दितानां विषमविषयतो ये मज्जतामाप्लवानां भवति शरणं एको विष्णुपोतो नराणाम्। और एक बार। भवजलधिगतानां द्वन्द्ववाताहतानां सुतदुहितृक्कलत्रत्राणभारार्दितानां विषमविषयतो ये मज्जताम् आप्लवानां भवति शरणं ये को विष्णुपोतो नराणाम् आज सीखा हुआ दोनों श्लोक 10 और 11 मेरे से रिवीजन होगा। अब सिर्फ ध्यान से सुन। श्लोका नंबर 10। माभेर्मन्दमनो व्यचिन्त्य बहुधा यमीश्वरं यातनाः नैवामी प्रभवन्ति पापरिपवः स्वामी ननु श्रीधरः आलस्यं व्यपनीय भक्ति सुलभं ध्यायस्व नारायणं लोकस्य व्यसनापनोदन करो दासस्य किं न क्षमः। वर्स नंबर 11। भवजलधिगतानां द्वन्द्ववाताहतानां सुतदुहितृक्कलत्रत्राणभारार्दितानां विषमविषयतो ये मज्जताम् आप्लवानां
भवति शरणं एको विष्णुपोतो नराणाम्. Repeat after me. Hare Krishna, Krishna कृष्ण Krishna, कृष्ण Hare हरे Hare, हरे हरे राम हरे राम Krishna राम राम Krishna, Hare हरे Hare, हरे Hare Rama, Rama Rama, Hare Hare. Hare हरे Rama, राम हरे राम राम Rama राम Rama, हरे